श्रीमहागणपति सहस्रनामस्तोत्रम्। व्यास उवाच। कथं नाम्नां सहस्रं स्वं गणेश उपदिष्टवान्। शिवाय तन्ममाचक्ष्व लोकानुग्रहतत्परा। ब्रह्मोवाच। देवदेवः पुरा रातिः पुरत्रयजयोद्यमे। अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ततस्तद्विघ्नकारणम् महागणपतिं भक्त्या समभ्यर्च्य यथाविधि। विघ्नप्रशमनोपायमपृच्छदपराजितः। सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयं। सर्वविघ्नैकहरणं सर्वकामफलप्रदम्। ततस्तस्मै स्वकं नाम्नां सहस्रमिदमब्रवीत्। अस्य श्रीमहागणपतिसहस्रनाममालामन्त्रस्य महागणपतिऋषिः, अनुष्टुप् छन्दः, श्रीमहागणपतिर्देवता गं बीजं हुं शक्तिः स्वाहा कीलकम्। श्रीमहागणपतिप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम्। गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः। एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः। लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः। सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः। भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः। हेरम्बः शम्बरः शम्भुर्लम्बकर्णो महाबलः। दन्दनो लम्पटो भीरुर्मेघनादो गणञ्जयः। विनायको विरूपाक्षो धीरशूरो वरप्रदः। महागणपतिर्बुद्धिप्रियक्षिप्रप्रसादनः। रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः। कुमारगुरुरीशानपुत्रो मूषकवाहनः। सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः। अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः। कटङ्कटो राजपुत्रः शालकः संमितोमितः। कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः। भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः। विश्वकर्ता विश्वमुखो विश्वरूपो निदिर्घृणिः। कविः कवीनां वृषभो ब्रह्मण्यो ब्रह्मणस्पतिः। ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः। हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः। कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित्। उमाङ्ककेलिकुतुकी मुक्तिदः कुलपालनः। किरीटी कुण्डलीहारी वनमाली मनोमयः। वैमुख्यहतदैत्यश्रीः पादाहतिजितक्षितिः। सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तहृत्। दुःस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः। सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः। पीताम्बरः खण्डरदः खण्डेन्दुकृतशेखरः। चित्राङ्गश्यामदशनो फालचन्द्रश्चतुर्भुजः। योगाधिपस्तारकस्थः पुरुषो गजकर्णकः। गणाधिराजो विजयस्थिरो गजपतिध्वजी। देवदेवः स्मरप्राणदीपको वायुकीलकः। विपश्चिद्वरदो नादो नादभिन्नबलाहकः। वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः। इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः। शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः। शम्भुतेजा शिवाशोकहारी गौरी सुखावहः। उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः। यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः। सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धा ककुष्पृतिः। ब्रह्माण्डकुम्भश्चिद्वोमफालः सत्यशिरोरुहः। जगज्जन्मलयोन्मेषनिमिषोऽग्न्यर्कसोमदृक्। गिरीन्द्रैकरदो धर्माधर्मोष्ठः सामबृंहितः। ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः। कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः। नदीनदभुजः सर्पाङ्गुलीकस्तारकानखः। भ्रूमध्यसंस्थितकरो ब्रह्मा विद्यामदोत्कटः। व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्नवोदरः। कुक्षिस्थयक्षगन्धर्वरक्षः किन्नरमानुषः। पृथ्वीकटिः सृष्टिलिङ्गः शैलोरुर्दस्रजानुकः। पाताळजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः। ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः। हृत्पद्मकर्णिकाशालिवियत्केलिसरोवरः। सद्भक्तध्याननिगडः पूजावारी निवारितः। प्रतापी कस्य पशुतो गणपो विष्टपीबली। यशस्वी धार्मिकस्वोजः प्रथमः प्रथमेश्वरः। चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः। रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः। तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः। नन्दानन्दितपीठश्रीर्भोगदाभूषितासनः। सकामदायिनी पीठस्फुरद्दुग्रासनाशयः। तेजोवती शिरोरत्नं सत्यानित्यावतंसितः। सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजाश्रयः। लिपिपद्मासनाधारो वह्निदामत्रयाश्रयः। उन्नतप्रपदो गूढगुल्फः संवृत्तपार्ष्णिकः। पीनजङ्गः श्लिष्टजानुस्थूलोरुप्रोन्नमत्कटिः। निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः। पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः। भग्नवामरदस्तुङ्गसव्यदन्तो महाहनुः। ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः। स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः। सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान्। सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः। सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः। रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः। रक्तेक्षणो रक्तकरो रक्तताल्मोष्ठपल्लवः। श्वेतश्वेताम्बरधरः श्वेतमाल्यविभूषणः। श्वेतातपत्ररुचिरः श्वेतचामरवीजितः। सर्वावयवसम्पूर्णसर्वलक्षणलक्षितः। सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः। सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम्। सर्वदैककरः बीजापूरी गदाधरः। इक्षुचापधरः शूली चक्रपाणिः सरोजभृत्। पाशीधृतोत्पलशाली मञ्जरीभृत् स्वदन्तभृत्। कल्पवल्लीधरो विश्वाभयदैककरो वशी। अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः। पूर्णपात्रीकम्बुधरो विधृतालिसमुद्गकः। मातुलुङ्गधरश्च्यूतकलिकाभृत्कुठारवान्। पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः। भारती सुन्दरीनाथो विनायकरतिप्रियः। महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः। रमा रमेश पूर्वाङ्गो दक्षिणो मा महेश्वरः। महीवराहमावाङ्गो रतिकन्दर्पपश्चिमः। आमोदमोदजननः सप्रमोदप्रमोदनः। समेधितसमृद्धश्रीर्वृद्धिः सिद्धिप्रवर्तकः। दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः। मदनावत्याश्रिताङ्घ्रिः कृत्तदौर्मुख्यदुर्मुखः। विघ्नसम्पल्लवोपघ्नसेवोन्निद्रमदद्रवः। विघ्नकृन्निघ्नचरणो द्राविणीशक्तिसत्कृतः। तीव्रप्रसन्ननयनो ज्वालिनी पालितैकधृक्। मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः। कामिनीकान्तवक्त्रश्रीरधिष्ठितवसुन्धरः। वसुन्धरा मदोन्नद्धमहाशङ्खनिधिप्रभुः। नमद्वसुमती मौलिमहापद्मनिधिप्रभुः। सर्वसद्गुरुसंसेव्यः शोचिष्केशहृदाश्रयः। ईशानमूर्धा देवेन्द्रशिखापवननन्दनः। अग्रप्रत्यग्रनयनो दिव्यास्त्राणां प्रयोगवित्। ऐरावतादिसर्वाशावारणावरणप्रियः। वज्राद्यस्तपरीवारो गणचण्डसमाश्रयः। जया जयपरीवारो विजया विजयावहः। अजितार्चितपादाब्जो नित्या नित्यावतंसितः। विलासिनीकृतोल्लासः शौण्डी सौन्दर्यमण्डितः। अनन्तानन्तसुखदः सुमङ्गलसुमङ्गलः। इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिनिषेवितः। सुभगा संश्रितपदो ललिता ललिताश्रयः। कामिनी कामनः काममालिनी केलिलालितः। सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः। गुरुगुप्तपदो वाचा सिद्धा वागीश्वरीपतिः। नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः। रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः। विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः। अमृताब्धिकृतावासो मदघूर्णितलोचनः। उच्छिष्टगण उच्छिष्टगणेशो गणनायकः। सार्वकालिकसंसिद्धिर्नित्यशैवो दिगम्बरः। अनपायोऽनन्तदृष्टिरप्रमेयो जरामरः। अनाविलो प्रतिरथो ह्यच्युतोऽमृतमक्षरम्। अप्रतर्क्योऽक्षयो जय्यो नाधारो नामयोमलः। अमोघसिद्धिरद्वैतमघोरो प्रमिताननः। अनाकारोऽब्धिभूम्यग्निबलघ्नो व्यक्तलक्षणः। आधारपीठ आधार आधाराधेयवर्जितः। आखुकेतन आशापूरक आखुमहारथः। इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः। इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः। इन्द्रगोपसमानश्रीरिन्द्रनीलसमद्युतिः। इन्दीवरदलश्यामः इन्दुमण्डलनिर्मलः। इद्मप्रियैडाभाग ईडाधामेन्दिराप्रियः। इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः। ईशानमौलिरीशान ईशानसुत ईतिह। ईषणात्रयकल्पान्त ईहामात्रविवर्जितः। उपेन्द्र उडुभृन्मौलिरुण्डेरकबलिप्रियः। उन्नतानन उत्तुङ्गः उदारत्रिदशाग्रणीः। ऊर्जस्वानूष्मलमद ऊहोपोहदुरासदः। ऋग्यजुस्सामसम्भूतिर्वृद्धिसिद्धिप्रवर्तकः। ऋजुचित्तैकसुलभः ऋणत्रयविमोचकः। लुप्तविघ्नः स्वभक्तानां लुप्तशक्तिः सुरद्विषां। लुप्तश्रीर्विमुखार्चानां लूता विस्फोटनाशनः। एकारपीठमध्यस्थः एकपादकृतासनः। एजिताखिलदैत्यश्रीरेधिताखिलसंश्रयः। ऐश्वर्यनिधिरैश्वर्यमैहिकामुष्मिकप्रदः। ऐरं मदसमोन्मेषः ऐरावतनिभाननः। ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः। औदार्यनिधिरौद्धत्यधुर्य औन्नत्यनिस्वनः। अङ्कुशः सुरनागानामङ्कुशः सुरविद्विषाम्। असमस्तविसर्गान्तपदेषु परिकीर्तितः। कमण्डलुधरः कल्पः कपर्दी कलभाननः। कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः। कदम्बगोलकाकारः कूष्माण्डगणनायकः। कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत्। खर्वः खड्गप्रियः खड्गखातान्तस्थः खनिर्मलः। खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः। गुणाढ्यो गहनो गस्थो गद्यपद्यसुधार्णवः। गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः। गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः। गुहाशयो गुहाब्धिस्थो गुरुगम्यो गुरोद्गुरुः। घण्टा घर्घलिका माली घटकुम्भो घटोदरः। चण्डश्चण्डेश्वरः सुहृच्चण्डीशश्चण्डविक्रमः। चराचरपतिश्चिन्तामणिचर्वणलालसः। छन्दोश्छन्दो वपुश्छन्दो दुर्लक्ष्यश्छन्दविग्रहः। जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः। जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः। झलज्झलोल्लसद्दानझङ्कारि भ्रमराकुलः। टङ्कारस्फारसंरावष्टङ्कारि मणिनूपुरः। ठद्वयी पल्लवान्तस्थ सर्वमन्त्रैकसिद्धिदः। डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः। ढक्कानिनादमुदितो ढौको डुण्डिविनायकः। तत्त्वानां परमं तत्त्वं तत्त्वं पदनिरूपितः। तारकान्तरसंस्थानस्तारकस्तारकान्तकः। स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत्। दक्षयज्ञप्रमदनो दाता दानवमोहनः। दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः। दन्तप्रभिन्नभ्रमालो दैत्यवारणदारणः। दंष्ट्रालग्नद्विपघटो देवार्धनृजगाकृतिः। धनधान्यपतिर्धन्यो धनदो धरणीधरः। ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः। नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः। निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः। परं व्योम परं धाम परमात्मा परं पदम्। परात्परः पशुपतिः पशुपाशविमोचकः। पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः। पद्मप्रसन्ननयनः प्रणताज्ञनमोचनः। प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः। फलहस्तः फणिपतिः फेट्कारफाणितप्रियः। बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली। ब्रह्मा ब्रह्मर्चितपदो ब्रह्मचारी बृहस्पतिः। बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः। बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः। भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः। भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः। भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः। मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तमनोरमः। मेखलावान् मन्दगतिर्मतिमत्कमलेक्षणः। महाबलो महावीर्यो महाप्राणो महामनः। यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः। यशस्करो योगगम्यो याज्ञिको याजकप्रियः। रसो रसप्रियो रस्यो रञ्जको रावणार्चितः। रक्षो रक्षाकरो रत्नगर्भो राज्यसुखप्रदः। लक्ष्यं लक्ष्यपदो लक्ष्यो लयस्थो लड्डुकप्रियः। लानप्रियो लास्यपरो लाभकृल्लोकविश्रुतः। वरेण्यो वह्निवदनो वन्द्यो वेदान्तगोचरः। विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः। वामदेवो विश्वनेता वज्रिवज्रनिवारणः। विश्वबन्धनविष्कम्भाधारो विश्वेश्वरप्रभुः। शब्दब्रह्मशमप्राप्यः शम्भुशक्तिगणेश्वरः। शास्ता शिखाग्रनिलयः शरण्यः शिखिरीश्वरः। षड्ऋतुकुसुमस्रग्वी षडाधारः षडक्षरः। संसारवैद्यः सर्वज्ञः सर्वभेषजभेषजम्। सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदनः। सिन्दूरितमहाकुम्भः सदसद्व्यक्तिदायकः। साक्षी समुद्रमथनः स्वसंवेद्यः स्वदक्षिणः। स्वतन्त्रः सत्यसङ्कल्पसामगानरतः सुखी। हंसो हस्तिपिशाचीशो हवनं हव्यकव्यभुक्। हव्यो हुतप्रियो हर्षो हृल्लेखा मन्त्रमध्यगः। क्षेत्राधिपक्षमा भर्ता क्षमा परपरायणः। क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः। धर्मप्रदोर्धधः कामदाता सौभाग्यवर्धनः। विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः। आभिरूप्यकरो वीरः श्रीप्रदो विजयप्रदः। सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः। मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः। प्रतिवादिमुखस्तम्भो रुष्टचित्तप्रसादनः। पराभिचारशमनो दुःखभञ्जनकारकः। लवस्त्रुटिः कलाकाष्ठा निमेषस्तत्परः क्षणः। घटीमुहूर्तं प्रहरो दिवा नक्तमहर्निशम्। पक्षो मासोऽयनं वर्षं युगं कल्पो महालयः। राशिस्तारातिथिर्योगो वारः करणमंशकम्। लग्नं होरा कालचक्रं मेरुः सप्तर्षयो ध्रुवः। राहुर्मन्दः कविर्जीवो बुधो भौमः शशी रविः। काला सृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं च यत्। भूरापोऽग्निर्मरुद्योमाहङ्कृतिः प्रकृतिः पुमान्। ब्रह्म विष्णुः शिवो रुद्रः ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः। साध्या विद्याधरा भूता मनुष्याः पशवः खगाः। समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातं जलं योगः पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं। वैखासनं भागवतं सात्वतं पाञ्चरात्रकं। शैवं पाशुपतं कालामुखं भैरवशासनं। शाक्तं वैनायकं सौरं जैनमार्हतसंहिता। सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं। बन्धो मोक्षः सुगं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा स्रौ षड्वौ षड्वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधः संविच्छमो यमः। एक एकाक्षराधारः एकाक्षरपरायणः। एकाग्रधीरेकवीरः एकानेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वातीतो द्वयातिगः। त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्मुखः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्विधवचो वृत्तिपरिवृत्तिप्रवर्तकः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्यकृत्। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवभावितः। पञ्चब्रह्ममयस्फूर्तिः पञ्चवारणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मिकः। षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः। षडध्वध्वान्तविध्वंसी षडङ्गुलमहाह्रदः। षण्मुखः षण्मुखभ्राता षड्भक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्विभयभञ्जनः। षट्तर्कदूरषट्कर्मनिरतः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः। सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः। सप्ताब्धिकेलिकासारः सप्तमातृनिवेशितः। सप्तच्छन्दो मोदमदः सप्तच्छन्दो मखप्रभुः। अष्टमूर्तिध्येयमूर्तिरष्टप्रकृतिकारणम्। अष्टाङ्गयोगफलभूरष्टपत्राम्बुजासनः। अष्टशक्तिसमृद्धश्रीरष्टैश्वर्यप्रदायकः। अष्टपीठोपपीठश्रीरष्टमातृसमावृतः। अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत्। अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यः विप्रियः। नवनागासनाध्यासी नवनिध्यनुशासिता। नवद्वारपुराधारो नवाधारनिकेतनः। नवनारायणस्तुत्यो नवदुर्गानिवेशितः। नवनाथमहानाथो नवनागविभूषणः। नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः। दशात्मको दशभुजो दशदिक्पतिवन्दितः। दशाध्यायो दशप्राणो दशेन्द्रियनियामकः। दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः। एकादशादिभिरुद्रैस्तुत एकादशाक्षरः। द्वादशोद्दण्डदोर्दण्डो द्वादशान्तनिकेतनः। त्रयोदशाभिधा विश्वे देवाधिदैवतम्। चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः। चतुर्दशादिविद्याढ्यश्चतुर्दश जगत्प्रभुः। साम पञ्चदशः पञ्चदशी शीतांशु निर्मलः। षोडशाधारनिलयः षोडशस्वरमातृकः। षोडशान्तपदावासः षोडशेन्दुकलात्मकः। कला सप्तदशी सप्तदशः सप्तदशाक्षरः। अष्टादशद्वीपपतिरष्टादशपुराणकृत्। अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः। अष्टादशलिपिव्यष्टिसमष्टिज्ञानकोविदः। एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः। चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः। सप्तविंशतितारेशः सप्तविंशतियोगकृत्। द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन्महाह्रदः। षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलातनुः। नमदेको न पञ्चाशन्मरुद्वर्गनिरर्गलः। पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः। पञ्चाशद्विष्णुशक्तीशः पञ्चषन्मातृकालयः। द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः। चतुष्षष्ट्यर्णनिर्णेता चतुष्षष्टिकलानिधिः। चतुष्षष्टिमहासिद्धयोगिनी वृन्दवन्दितः। अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः। चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः। शतानन्दः शतधृतिः शतपत्रायते क्षणः। शतानीकः शतमखः शताधारावरायुधः। सहस्रपत्रनिलयः सहस्रफणभूषणः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। सहस्रनाम संस्तुत्यः सहस्राक्षबलापहः। दशसाहस्रफणभृत्फणिराजकृतासनः। अष्टाशीतिसहस्राद्यमहर्षिस्तोत्रयन्त्रितः। लक्षाधीशप्रियाधारो लक्षाधारमनोमयः। चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशितः। चतुरशीतिलक्षाणां जीवानां देहसंस्थितः। कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः। शिवाभवाद्युष्टकोटिविनायकधुरन्धरः। सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः। त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः। अनन्तनामानन्तश्रीरनन्तानन्तसौख्यदः। इति वैनायकं नाम्नां सहस्रमिदमीरितम्। इदं ब्राह्मे मुहूर्ते वै यः पठेत् प्रत्यहं नरः। करस्थं तस्य सकलमैहिकामुष्मिकं सुखम्। आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः। मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता। सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता। जगत्संयमनं विश्वसंवादो वादपाटवम्। सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम्। औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यता। ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता। धनधान्याभिवृद्धिश्च सकृदस्य जपाद्भवेत्। वश्यं चतुर्विधं नृणां जपादस्य प्रजायते। राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः। जप्यते यस्य वस्यार्धं सदा सस्तस्य जायते। धर्मार्थकाममोक्षाणामनायासेन साधनम्। शाकिनी डाकिनी रक्षो यक्षो रगभयापहम्। साम्राज्यसुखदं चैव समस्तरिपुमर्दनम्। समस्तकलहध्वंसि दग्धबीजप्ररोहणम्। दुःखप्रशमनं क्रुद्धस्वामिचित्तप्रसादनम्। षट्कर्माष्टमहासिद्धित्रिकालज्ञानसाधनम्। परकृत्योपशमनं परचक्रविमर्दनम्। सङ्ग्रामरङ्गे सर्वेषामिदमेकं जयावहम्। सर्वबन्ध्यात्वदोषघ्नं गर्भरक्ष्यैककारणम्। पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदम्। देशे तत्र न दुर्भिक्षमीतयो दुरितानि च। न तद्गृहं जहाति श्रीर्यत्रायं पठ्यते स्तवः। क्षयकुष्ठप्रमेहार्षो भगन्धरविशूचिकाः। गुल्मं प्लीहानमस्मानमतिसारं महोदरं। कासं श्वासमुदावर्तं शूलशोकादिसम्भवम्। शिरोरोगं वमिं हिक्कां गण्डमालामरोचकम्। वातपित्तकफद्वन्द्वत्रिदोषजनितज्वरम्। आगन्तुं विषमं शीतमुष्णं चैकाहिकादिकम्। इत्याद्युक्तमनुक्तं वा रोगं दोषादिसम्भवम्। सर्वं प्रशमयत्यासु स्तोत्रस्यास्य सकृज्जपात्। सकृत्पाठेन संसिद्धिस्त्रीशूद्रपतितैरपि। सहस्रनाममन्त्रोऽयं जपितव्यः शुभाप्तये। महागणपते स्तोत्रं सकामः प्रजपन्निदम्। इच्छितान् सकलान् भोगानुपभुज्येह पार्थिवान्। मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः। चन्द्रेन्द्रभास्करोपेन्द्र ब्रह्म सर्वादिसद्मसु। कामरूपः कामगतिः कामतो विचरन्निह। भुक्त्वा यथेप्सितान् भोगानभीष्टान् सह बन्धुभिः। गणेशानुचरो भूत्वा महागणपते प्रियः। नन्दीश्वरादिसानन्दी नन्दितः सकलैर्गणैः। शिवाभ्यां कृपया पुत्र निर्विशेषं च लालितः। शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः। जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते। निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः। योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंस्थितः। निरन्तरोदितानन्दे परमानन्दसंविदि। विश्वोत्तीर्णे परे पारे पुनरावृत्तिवर्जिते। लीनो वैनायके धाम्नि रमते नित्यनिर्वृतः। यो नामभिर्हुनेदेतैरर्चयेत् पूजयेन्नरः। राजानो वश्यतां यान्ति रिपवो यान्ति दासतां। मन्त्राः सिद्ध्यन्ति सर्वेऽपि सुलभास्तस्य सिद्धयः। मूलमन्त्रादपि स्तोत्रमिदं प्रियतरं मम। नभस्ये मासि शुक्लायां चतुर्थ्यां मम जन्मनि। दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत्। अष्टद्रव्यैर्विशेषेण जुहुयाद्भक्तिसंयुतः। तस्येप्सितानि सर्वाणि सिद्ध्यन्त्यत्र न संशयः। इदं प्रजप्तं पठितं पाठितं श्रावितं श्रुतं। व्याकृतं चर्चितं ध्यातं विमृष्टमभिनन्दितम्। इहामुत्र च सर्वेषां विश्वैश्वर्यप्रदायकम्। स्वच्छन्दचारिणाप्येष येनायं धार्यते स्तवः। स रक्ष्यते शिवोर्भूतैर्गणैरध्युष्टकोटिभिः। पुस्तके लिखितं यत्र गृहे स्तोत्रं प्रपूजयेत्। तत्र सर्वोत्तमा लक्ष्मीः सन्निधत्ते निरन्तरम्। दानैरशेषैरखिलैर्व्रतैश्च तीर्थैरशेषैरखिलैर्मखैश्च। न तत्फलं विन्दति यद्गणेशसहस्रनाम्नां स्मरणेन सद्यः। एतन्नाम्नां सहस्रं पठति दिनमणौ प्रत्यहं प्रोज्जिहासे। सायं मध्यन्दिने वा त्रिशवणमधवा सन्ततं वा जनो यः। सस्यादैश्वर्यधुर्यः प्रभवति वचसां कीर्तिमुच्चैस्तनोति। प्रत्यूहं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः। अकिञ्चनोऽपि मत्प्राप्तिचिन्तको नियताशनः जपेत्तु चतुरो मासान् गणेशार्चन तत्परः। दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमित्याज्ञा पारमेश्वरी। आयुष्यं वीतरोगं कुलमतिविमलं सम्पदश्चार्तदानाः कीर्तिर्नित्यावदाता भणितिरभिनवा कान्तिरव्याधिभव्या। पुत्राः सन्तः कलत्रं गुणवदभिमतं यद्यदेतच्च सत्यं नित्यं यस्तोत्रमेतत् पठति गणपतेस्तस्य हस्ते समस्तम्। गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतिर्लक्ष्यः प्रदक्षिप्रप्रसादनः अमोघसिद्धिरमितो मन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशा पूरको वरदः शिवः। काश्यपो नन्दनो वाचा सिद्धो ढुण्ढिविनायकः मोदकैरेभिरत्रैकविंशत्या नामाभिः पुमान् यः स्तौति मद्गतमना ममाराधन तत्परः। स्तुतो नाम्नां सहस्रेण तेनाहं नात्र संशयः। नमो नमः सुरवरपूजिताङ्घ्रये नमो नमः निरुपममङ्गलात्मने नमो नमो विपुलपदैकसिद्धये नमो नमः करिकलभाननाय ते। किङ्किणीगणरणितस्तव चरणः प्रकटितगुरुमतिचरितविशेषः मदजललहरी कलितकपोलः शमयतु दुरितं गणपतिदेवः। इति श्रीगणेशपुराणे उपासनखण्डे महागणपतिप्रोक्तं श्रीमहागणपतिसहस्रनामस्तोत्रं सम्पूर्णम्।